वितन्दिवसुधां कृत्स्नां वयमन्ये च वानरः दशनागबला केचित् दशगुणोत्तरा केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमः सन्धिचौकबला केचित् वायुबलो मम अप्रमेयबलाश्चान्ये तत्रासन् हरियोधवः ईदृग्विधैस्तु हरिभृव्रतो दन्दनगायुधैः सदसहस्रैश्च कोटिभिरयुधैरपि आगमिष्यति सुग्रीव सर्वेषां निषूदनः नेयमस्ति पुरी लङ्का न यूयं न च रावणः यस्मादि इक्ष्वाकु नातेन बद्धं वैरं महात्मना इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे चैत्यप्रासाददाहो नाम 340 सर्गः।